ॐ श्रीगणपतये नमः। अथ श्रीगणेशकवचम्। गौर्योर्वाच एषोति चपलो दैत्यान् वाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिषत्तमाम्। दैत्यानानाविधा दुष्टः साधु देवाद्रुहखलः। अतो यस्यर्णथे किं चित्त्वं रक्षार्थबुद्धिमर्हसि। मुनिरुवाच ध्याये सिंहगतं विनायकममुं दिग्बाहुमाध्यं युगे त्रेतायातु मयूरवाहनममुं खड्वाहुकं सिद्धिदं। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तूर्ये तु द्विभुजं शीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदर। नयने भालचन्द्रस्तु गजास्यस्तवोष्टपल्लवो। जिह्वां पातु गणाक्रीडा चिबुकं गिरिजासुता। पादं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणोपासपाणिस्तु नासिकां चित्तितार्थद। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः। लिङ्गं गुञ्जं सदा पातु वक्रतुण्डो महाबलः। गणाक्रीडो जानुजङ्घे उरुमङ्गलमूर्तिमान्। एकदन्तो महाबुद्धि पादो गुल्फो सदावतु। क्षिप्रप्रसादनो बाहु पाणि आकाशप्रसूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनासन। सर्वाङ्गनीमयूखेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतु सदावतु। आमोदस्त्वग्रतः पातु प्रमोदपृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्रेयां सिद्धिदायकः। दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्तव्या द्वायव्यां गजगर्णक। कौमार्यानिधिपपाया दिशान्यामीशनन्दनः। दिवो व्यालेदनन्दस्तु रात्रो सन्ध्यासु विघ्नहर। राक्षसासुरवेताल ग्रहभूतपिशाचता। पाशाङ्कुशधरः पातु रजः सत्त्वमतः स्मृतिः। ज्ञानं धर्म च लक्ष्मी च लज्जा कीर्ति तथा कुलम्। वपुर्धनः च धान्यश्च। गृहदारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जाम्बिकः पातु गजाश्रवां विकटोऽवतु। भूर्जपत्रलिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्ष पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारस्तनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवार जपेदेत दिनानामेकविंशतिमा। तत्फलमवाप्नोति साधको नात्र संशयः। 21वारं च पठेतावद्विनान्य कराग्रहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठदेतत्त्रिवारतः स्वराजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदङ्गलाय च ते नाथ माण्डव्याय महर्षये। मञ्झं सौप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधस्य भवेत् कचेत्। राक्षसासुरवेताला दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां 86तमे अध्याये श्रीगणेशकवचं संपूर्णम्। इस प्रकार से इस गणेश कवच को जो लगातार 21 दिन तक इसका पाठ करता है, भगवान गणेश जी के कृपा से उसके घर में सभी प्रकार की सुख संपत्ति आदि की वृद्धि होती है, धन धान्य की वृद्धि होती है और बंधी बंधन से मुक्त हो जाता है, रोगी को रोग से मुक्ति मिलती है और जो विद्यार्थी हैं उन्हें विद्या की प्राप्ति होती है और घर में किसी प्रकार का कोई कष्ट हो वह सभी दूर हो जाते हैं। अतः इस गणेश कवच का नित्य 21 दिन तक पाठ करना चाहिए। भगवान गणेश जी की कृपा से उसके वहाँ सभी प्रकार की धन, विद्या, ऐश्वर्य, रिद्धि सिद्धि की हमेशा कृपा बनी रहती है। बोलो गजानन भगवान की जय।